ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अध चतुर्थोऽध्यायः। ज्ञान कर्म संन्यास योगः। श्री भगवानुवाच इवौ विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान् मनवे प्रागु मनुरिक्ष्वागवे ब्रवीत् एवं परम्परा प्राप्तम् इमौ राजर्षये विदुः सत्कालनेहे महता योगो नष्टः परन्तप स एवायं मया तेत्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सगासेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् तुमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे विदितानि जन्मानि तव सार्जुन तान्यहौ वेद सर्वाणि न त्वौ वेद परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यथा यथा हि धर्मस्य कलानिर्भवति भारत अय्युक्तानमधर्मस्य तदात्मानं सुहृदां जयम् परित्राणाय साधूनां विनाशाय स दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म समे दिव्यम् एवै यो वेति तद्वदः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतराग भयक्रोधाः मन्मया मामुपाश्रिताः भगवो ज्ञान तपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त हि देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः तस्य कर्तारमभिमां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्बन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्म भिन्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतम् किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षये सुभात् कर्मणो हि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गगना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञाननिधन्न कर्माणं तमाहुः पण्डितं पुताः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्ते निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यदचित्तात्मा त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य
ज्ञानावस्थितचेतसक यज्ञाया शरदः कर्म समकरं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते प्रमाक्नावपरे यज्ञं यज्ञैव यज्ञो यज्ञनैवोपजुह्वति श्रोत्रादीन्द्रियान् मन्ये संयमाग्निषु जुह्वति सप्तदीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वानीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मयस्य योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञादयोगज्ञ योगयज्ञान् तथा परे स्वाध्यायज्ञानयज्ञा च यदयः संसितौ व्रताः अपने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुत्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वे एते यज्ञविदः यज्ञक्षपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायल्लोकेऽस्त्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञाः विदधा ब्रह्मणो मुखे कर्मण्यान् वित्ति तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपादेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तद्वद्दर्शिनः यज्ञात्वा न पुनर्मोहं ये यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यतो मयि अभिच्छेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यदैतांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कृते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्त्वयि योगसंसिद्धक कालेनात्मनि विन्दति श्रद्धावा लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणातिगच्छति अज्ञश्रद्धानाच्च संशयात्मना विनश्यति नायल्लोके स्थितिः परः न सुखं संशयात्मनः योगसन्न्यस्तकर्मणां ज्ञानसञ्जिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हृदस्थं ज्ञानासीनात्मनः चित्वैनं संययोगम् आदिष्टोदिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थोऽध्यायः। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संशशि ये श्रेय एतयोरेकं
तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगे विशिष्यते ज्ञेयस्नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हिम महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगौ पृक्पालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्संख्यै प्राप्यते स्थानं तद्योगैरभिगम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तु मयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणातिगच्छति योगयुक्तो विसुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मबोधात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तद्भवेत् पश्यन् शृण्वन् सुपन् जिघ्रन् अस्नन् गच्छन् सुभवन् स्वसन् प्रबलन् विच्युतन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्धन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युद्धः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुद्धः कामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वसी नवद्वारे प्रोदेहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजिति प्रभुः न कर्मफलं संयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पायपं न चैव सुकृतौ विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तदज्ञानं येषां नासीदमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तथात्मानः तन्निष्ठा तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ते ब्राह्मणे कवि अस्तिनि सुनी सैव स्वभागे च पंडिता समदर्शिनः इहैवदये निजतः सर्गग येषां सांसे स्थितिं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रगृह्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य शाप्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः भाग्यस्पर्शेष्वसक्तात्मा विन्दन् यान्मदि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमनुष्णुते ये हि संस्पर्शचा मोहाः दुःखे योनय एव ते आद्यन्तवन्दः कौन्तेय न तेषु रमते बुतः शक्नोति ऐव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुगेन्द्ररारामः तदा ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः चिन्तन् द्वैता यदात्मानः सर्वभूते हिते रताः
कामक्रोधवियुक्तानां यदीनाय यदशेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा पगिर्भाग्यान् चक्षुश्चैवाग्रे प्रवोः प्राणापानौ समाकृत्वा नासाप्यन्तचारिणौ यदीन्द्रमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरम् सुकृतं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ श्री परमात्मने नमः। अध षष्ठोऽध्यायः आत्मसंयमयोगः। श्री भगवानुवाच अनासक्तिः कर्मफलं कार्यं कर्म करोति ह्यः स सन्न्यासी स योगी च न निर्घ्नचाक्रियः यं सन्न्यासमिति प्राहुः योगं तौ विद्धि पाण्डव नज्ञसन्न्याससङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनोर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते यथा हि नेन्द्रियार्थेषु न कर्म स्वनुशस्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते उत्तरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव हि आत्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु सद्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोषणसुखदुःखेषु तथा मानापमानयोः ज्ञानाविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त युच्यते योगी समलोष्टाश्मकाञ्चनः सुगृन्मित्रार्यदाशीन मध्यस्तत्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रगसि सिद्धः एकाकी यदचित्तात्मा निराशीरपरिग्रहः सुसौ देशे प्रतिष्ठाप्य स्थिरमानसमात्मनः नात्युश्रितं नातिनीचं शैलाजिन कुचोत्तरम् तद्रैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्यासने युञ्यात् योगमात्मविसुद्धये समङ्गाय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विक्तभीः ब्रह्मचारि व्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीद मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चादिस्वप्नशीलस्य जाग्रतो नैव सार्जुन युक्ताहारविकारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यथा विनयतं चित्तम् आत्मन्येव वतिष्ठते निःस्पृहः सर्वकामेभ्यः
युक्त युच्युच्यते तथा यदा दीपो निवातस्तक नेङ्कते शोभमा स्मृता योगिनो यदचित्तस्य युज्ञतो योगमात्मनः यत्रो परमदे चित्तं निर्दै योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुगमात्यन्तिकै यद्यत् बुद्धिग्राह्य मदीन्द्रियं वेति यत्र न चैवायं सिदितच्छलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नातिकं ततः यस्मिन् स्थितो न दुःखेन करुणापि विशाल्यते तौ विद्या दुःखसंयक योगै योगसञ्चितं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य शमन्ततः शनैः बुद्ध्या दृढीकृता त्रिदिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमैतत् आत्मन्येव वसन्नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति चान्तरससं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषक सुखेन ब्रह्म संस्पर्शम् अद्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतिस्थितै यो मां भजत्योगत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मदः अर्जुन उवाच यो यै योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि सञ्चलत्वा स्थितितं स्थिराम् सञ्जलं हि मनः कृष्ण ब्रह्मादिबलवत्तृटं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असम्यददात्मना योगः दुष्प्राप्य इति मे मदिः वश्यात्मना तु यदता सख्यो वाप्तुमुपायतः अर्जुन उवाच अयदि श्रद्धायो भेदः योगाचलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चित् नोभयविभ्रष्टक छिन्नाभ्रमिव नश्यति अप्रदिष्टो महाभागो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेतुमर्यस्य शेषतः द्वन्द्वः संशयस्यास्य चेता न युयुबध्यते श्रीभगवानुवाच पार्थ नैवेगनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तादगच्छति प्राप्य पुण्यकृता लोकान् उषित्वा शाश्वती समाः सुसीनां सीमतां केः
योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरल्तरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यदते चदतो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते एव सोऽभिसख जिज्ञासुरभि योगस्य सप्त ब्रह्मादि वर्तते प्रयत्नाद्यमानस्तु योगी संसुप्त किल्पिषः अनेक जन्म संसिद्धः ततो यादि पराङ्गतिम् तपस्विप्योऽधिको योगी ज्ञाननिप्योऽपि मदोऽधिकः कर्मभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गते नान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मदः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः।